प्रपंच विलयम् अपवर्गम् आहुः। अद्वैतिनां पक्षः प्रपंचस्य विलयः प्रपंचनाशः अविद्या निर्मितो हि प्रपंचः स्वप्न प्रपंचवत् प्रबोधेनैव ब्रह्मविद्यया विलीनायां स्वयमेव विलीयते। तत्र अविद्या उपादानकः प्रपंचः। यथा यथा अविद्या ब्रह्मविद्यया अविद्या निवर्तते तथा तदुपादानकः प्रपंचोऽपि निवर्तते। अविद्या निवर्तकं तत्त्वज्ञानं तत्त्वज्ञानेन अविद्यायां निवृत्तायां तदुपादानकः प्रपंचोऽपि विलीयते इति। तत्र दृष्टान्तः उच्यते स्वप्नप्रपंचवत् इति। स्वप्नप्रपंचः यथा वा ज्ञानेन निवर्तते तद्वत् बाह्यप्रपंचः अपि ज्ञानेन निवर्तते। तथा हि श्रुतिः यत्र हि द्वैतम् इव भवति परं पश्यति यत्र तु अस्य सर्वम् आत्मैव अभूत् तत् केन कं पश्येत् इति। तत् नाम तदा इत्यर्थः। यत्र हि द्वैतम् इव भवति यदा तावत् द्वैतम् इव भवति नाम दृश्यते इत्यर्थः। अनुभवति इत्यर्थः। भवति नाम अनुभवति। तत् तदा इतरः इतरं पश्यति। यत्र तु यदा तु अस्य सर्वम् आत्मैव अभूत् यदा तावत् अस्य पुरुषस्य सर्वम् आत्मैव अभूत् नाम भवेत् इत्यर्थः। भवेत् आत्मैव अनुभवविषयः भवेत् अनुभवविषयः भवेत् तदा तत् तदा केन उपायेन कः इति योजनीयं। कः कं पश्येत् द्वितीयाभावात्। अत्र द्वैतम् इव भवति इत्यस्ति। इव शब्दः अलीकार्थकः। द्वैतं नास्ति इत्यर्थः। द्वैतस्य मिथ्यात्व प्रतिपादनार्थम् इव शब्दः वर्तते तत्र इति। तदिदमपि इदं मतमपि प्रपंचस्य अविद्या निर्मितत्व निराकरणेन परमार्थत्व प्रतिपादनात् निरस्तमेव। पूर्वमेव किम् अयं प्रपंचः नास्त्येव वा ओम् इति चेत् इति आरभ्य तत्र प्रपंचस्य अविद्या उपादानकत्वं खण्डितमस्ति। अतः पुनः तत्र अस्य खण्डनं न कर्तव्यम्। आत्मैवेदं सर्वम् इति सर्वस्य आत्मा भोक्ता इत्यर्थः। तर्हि आत्मैवेदं सर्वम् इति अस्ति कोऽर्थः इति चेत् सर्वस्यापि आत्मा भोक्ता आत्मैवेदं सर्वम् इति। तत्र राजा राष्ट्रम् इतिवत्। राजा राष्ट्रम् इतिवत्। सर्वस्य राष्ट्रस्यापि राजा अधिपतिः शेषी शेषी नाम भोक्ता तज्जन्य फलभाक् इत्यर्थः। तथा यः कामयेत राष्ट्रं स्यामिति तदेव वर्तते। यः कामयेत राष्ट्रं स्यामिति राष्ट्रस्य भोक्ता स्यामिति अर्थः। यथा यः कामयेत सर्वमिदं भवेयम् इति सर्वस्य भोक्ता भवेयम् इत्यर्थः। तथा आत्मा सर्वमिति सर्वस्य आत्मा भोक्ता इत्यर्थः। सामानाधिकरण्यं यदस्ति तत्र भोक्तृ भोग्यभावेन भवति। सर्वं भोग्यं आत्मा भोक्ता इत्यर्थः। यत्र हि द्वैतमिव भवति इति द्वैतभावस्य भ्रान्तित्ववचनं तद् औपचारिकं। यत्र हि द्वैतमिव भवति नाम द्वैतयुक्ततया अनुभवति इत्यर्थः। द्वैतयुक्ततया अनुभवति इत्यर्थः उक्तः। तत्र प्रश्नः क्रियते तर्हि यत्र हि द्वैतमिव भवति इत्यत्र द्वैतभावः भ्रान्तिसिद्धः। द्वैतभावस्य भ्रान्तित्ववचनम् इत्यस्ति। द्वैतभावस्य भ्रान्तित्वं नाम द्वैतज्ञानस्य भ्रान्तित्वम् इत्यर्थः। द्वैतभावस्य अथवा द्वैतभावः द्वैताख्यः यः भावः सः भ्रान्तिसिद्धः भ्रान्तिविषयः इति वचनं। तद् औपचारिकं। यथा खलु स्वप्न प्रपंच इंद्रिय इंद्रजाल मृगतोयादिः स्वप्न प्रपंचः भवति।
इन्द्रजालम् अस्ति, मृगतोयम् अस्ति, मृगतृष्णा इति उच्यते। कियन्तञ्चित् कालं दृष्टिपथम् आपन्नः पश्चात् विलीनः भोग्यताम् अतिवर्तते, तथा अयं शरीरेन्द्रिय विषय रूप प्रपंचोपि अस्य आत्मनः कियन्तञ्चित् कालम् उपभोग्य सन् पश्चात् विनाशात् अनुपभोग्यः भवति इति अनेन सादृश्येन भ्रान्तिरिति उपचारेण उच्यते। पुरुषाणां विषयभोगेषु आस्था निवर्तनेन मुक्तौ अभिरुचिं जनयितुम् अयम् आशयः द्वैतभावः भ्रान्तिसिद्धः इति उच्यते। द्वैतभावः भ्रान्तिसिद्धः इत्यस्य कोऽर्थः? द्वैतभावः कादाचित् कः इत्यर्थः। द्वैतभावः वस्तुतः नास्ति इति न, द्वैतभावः कादाचित् कः इत्यर्थः। कथं पश्यतु, स्वप्नप्रपञ्चः कादाचित् कः भवति, इन्द्रजालं कादाचित् कमेव भवति, मृगतृष्णा कादाचित् की भवति। किञ्चित् कालं, कियन्तञ्चित् कालं, कस्मिंश्चित् कालविशेषे दृष्टिपथम् आपन्नः ज्ञायते अस्माभिः। यावत् पर्यन्तं स्वप्नप्रपञ्चः भवति, इन्द्रजालं भवति, मृगतोयं भवति, तावत् पर्यन्तं किञ्चित् भोग्यत्वम् अस्ति। सुखं वा भवति, दुःखं वा भवतु, अनन्तरं तु भोग्यत्वं तु नास्ति। तद्वत् शरीर इन्द्रिय विषय रूप प्रपञ्चोपि आत्मनः किञ्चित् कालम् उपभोगयोग्यः भवति, उपभोग्यः भवति, उपभोगविषयः भवति, पश्चात् उपभोगविषयः न भवति। तावता दृष्टान्त दाष्टान्तिक भावः। एवञ्च अयं प्रपञ्चः भ्रान्तिसिद्धः इति तेन सादृश्येन उच्यते। शुक्तिरजतमस्ति, शुक्तिरजतं यदा ज्ञायते तदानीं किञ्चित् कालम् आनन्दः भवति। यदि नेदं रजतम् इति ज्ञायते तदानीं तु उपभोग्यत्वं नास्ति इति यथा उच्यते तद्वत् तावता प्रपञ्चस्य असत्यत्वं नास्ति इति वदति। अनन्तरम् इदं सर्वं किमर्थम् उच्यते तथा इति प्रश्नः। तत्र उच्यते पुरुषाणां विषयभोगेषु आस्था निवर्तनीया, मुक्तौ अभिरुचिः निवर्तनीया, मुक्तौ अभिरुचिः संपादनीया। मुक्तौ अभिरुचिः कदा भवति? अत्र भोग्यता ज्ञानं गच्छति चेदेव। यदपि यत्रत्वस्य सर्वम् आत्मैव अभूत् इति वर्तते, तत्र मुक्तात्मविषयकम् इदं वाक्यं। यत्र तु अस्य मुक्तात्मनः यदा सर्वम् आत्मैव अभूत्, तत्र अद्वैतं भवति। सर्वम् आत्मैव अभूत् नाम कोऽर्थः? आत्मभिन्नं नास्ति, सर्वम् आत्मैव भवति। सर्वम् आत्मैव अभूत् इत्यस्य कोऽर्थः? सर्वम् आत्मभिन्नम् अभूत्, आत्मतादात्म्यापन्नम् अभूत् इत्यर्थः। अद्वितीयत्ववचनम् अस्ति किल इति चेत् तदपि न प्रपञ्चस्वरूपनिषेधार्थं, प्रपञ्चस्वरूपं न निषेधति, किन्तु सत एव प्रपञ्चस्य आत्मसम्बन्धनिषेधार्थम् अयं प्रपञ्चः आत्मसम्बन्धी न। यत्र तु अस्य सर्वम् आत्मैव अभूत्, सर्वे पदार्थाः सन्ति, बाह्याः पदार्थाः प्रमाणसिद्धाः पदार्थाः सन्ति, ते सर्वेपि अस्य आत्मैव भवन्ति। कथम् इति चेत् तेषाम् आत्मसम्बन्धः अनेन त्यक्तः। तेषाम् आत्मसम्बन्धः अत्र कश्चन वर्तते। लोक उदाहरणम् एवं वर्तते। कस्यचित् पुरुषस्य पत्नी, पुत्रः, माता पितरौ सर्वेपि सन्ति, भगिनी, भ्रातरः सर्वेपि सन्ति। वयं वदामः एते सर्वे बन्धुजनैः सहितः सः वर्तते इति वदामः। स तु विद्यायां रतः वर्तते। यदा तु तस्य सर्वं विद्यैव अभूत् इत्युक्तौ कोऽर्थः? एते सर्वे बन्धवः सन्ति, बहवः पदार्थाः सन्ति, धनमस्ति, स्वम् अस्ति, क्षेत्रादिकम् अस्ति। अस्य यदा विद्यैव इति भवति तदानीं कोऽर्थः?
अन्यत्र दृष्टिः नास्ति, अन्येषां सम्बन्धः त्यक्तः इत्यर्थः। यथा लोके यस्य यस्य न किञ्चिदपि बान्धवः वित्तं वा अस्ति उपरि वदति तेन अस्य अयमर्थः। पुनः पठामि। सत एव प्रपञ्चस्य आत्मसम्बन्धनिषेधार्थम् अस्येति वचनात् अस्य इति कथनेन किं भवति? सः अस्ति अस्य सर्वम् आत्मैव अभूत् इति उच्यते। न हि अत्र एतावद् उच्यते यत्र सर्वम् आत्मैव अभूत्, यत्र सर्वम् आत्मैव अभूत्, सर्वम् आत्मैव अभूत् इति नोच्यते। यत्र तु अस्य सर्वम् आत्मैव अभूत् इति उच्यते। तेन अस्य अयमर्थः। यत्र यस्याम् अवस्थायां मुक्तौ इत्यर्थः। मया पूर्वमेव उक्तं किल, यत्र इत्यस्य यदा इति अर्थवर्णनम्। इदमेव अर्थवर्णनम् अस्माकं भाष्यकारैः क्रियते। यत्र यस्याम् अवस्थायां किमस्ति? अस्य आत्मनः दृश्यत्वेन, दर्शन साधनत्वेन, दर्शन आयतनत्वेन वा, दर्शन स्थान आयतनं नाम स्थानं वा न किञ्चित् अन्यत् सम्बन्धि विद्यते। नाम ज्ञातव्यत्वेन, ज्ञान साधनत्वेन, ज्ञान आयतनत्वेन किञ्चिदपि नास्ति, किन्तु आत्मैव अस्य सर्वं, नान्यत् किञ्चित्। तदा केन कं पश्येत् इत्यर्थः। उदाहरणं वदति। यथा लोके यस्य न किञ्चिदपि बान्धवः वित्तं वा अस्ति, स एवं वदति, न मे किञ्चित् अस्ति, अहमेव सर्वम्। यस्य पुरुषस्य बान्धवोऽपि नास्ति, वित्तमपि नास्ति, सा किं वदति? न मे किञ्चित् अस्ति, अहमेव सर्वम्, अहमेव सर्वम्। तत्र सम्बन्ध्यन्तरं न किञ्चित् अस्ति इति एतावद् विवक्षितम्। सर्वं त्यक्तवान् इत्यर्थः। सर्वं त्यक्तवान् इति तस्य स्वतः एव नास्ति, उभयथा भवितुमर्हति। तद् विवाहार्थं गच्छति, कन्यादर्शनार्थं कश्चन आहूयते, सः गच्छति, सः पृच्छति कन्यायाः पिता, तव मातापितरौ कुत्र, भ्राता कुत्र, भगिनी कुत्र, भ्रातृजाया वा कोऽपि नास्ति, भवान् एकाकी आगतः इति चेत् अहमेव सर्वमिति वदति। तादृशाः अपि केचन भवन्ति किल, अहमेव सर्वं, मम कोऽपि अन्यः नास्ति इति। वित्तम् अपि नास्ति, तर्हि कोऽपि न दास्यति। अन्य एते सर्वे न भवन्ति, वित्तं मात्रम् अस्ति चेत् अवश्यं दास्यन्ति, तद् प्लस् भवति। एते सर्वेपि सन्ति, वित्तमपि अस्ति इत्युक्तौ मध्यमं भवति। लोके इदानीन्तनकाले वित्तमपि नास्ति, बान्धवाः अपि न सन्ति इत्युक्तौ कोऽपि न दास्यति, सामान्यतः उक्तं मया उदा। एवं मुक्तौ आत्मैव आत्मनः सर्वमिति सम्बन्ध्यन्तराभावमात्रं विवक्षितं, न प्रपञ्चस्वरूपाभावः। प्रपञ्चस्वरूपं तु अस्ति, प्रपञ्चस्वरूपसम्बन्धः अस्य नास्ति। तस्मात् न प्रपञ्चविलयो मोक्ष इति मोक्षः, किन्तु प्रपञ्चसम्बन्धविलयः। त्रेधा हि प्रपञ्चः पुरुषं बध्नाति। भोगायतनं शरीरं, भोगस्थानं शरीरं, भोगसाधनानि इन्द्रियाणि, भोगसाधनानि इन्द्रियाणि, भोग्याः शब्दादयो विषयाः। किल शब्दादयः विषयाः, भोगसाधनानि इन्द्रियाणि, भोगायतनं शरीरम्। इदं न्यायभाष्यवाक्यमिदं। तद्वाक्यं तथैव अत्र लिख्यते। भोगायतनं शरीरं, भोगसाधनानि इन्द्रियाणि, भोग्याः शब्दादयः। त्रिभिरेव अस्य संसारो भवति। त्रिभिरेव। भोग इति सुखदुःखविषयः अपरोक्षानुभवः उच्यते। सुखदुःख अन्यतर साक्षात्कारः भोगः भवति। तदस्य त्रिविधस्यापि बन्धस्य आत्यन्तिको विलयः मोक्षः। स्वसिद्धान्ते बन्धनिवृत्तिः मोक्षः इति वदति। आनन्दविषये अग्रे वक्ष्यति। इदानीं तु किम् उक्तवान्? प्रपञ्चविलयो मोक्षः। प्रपञ्चविलयो नाम वस्तुतः प्रपञ्चस्य सम्बन्धः नास्ति इत्यर्थः। किमिदम् आत्यन्तिकत्वं? पूर्वोत्पन्नानां शरीरेन्द्रियविषयाणां विनाशः। किमिदम् आत्यन्तिकत्वं? किमिदम् आत्यन्तिकत्वं? पूर्वोत्पन्नानां शरीरेन्द्रियविषयाणां विनाशः। शरीर इन्द्रिय विषयाणां पूर्वोत्पन्नानां विनाशः। अनुत्पन्नानां च आत्यन्तिकः अनुत्पादः।
अनुत्पन्नानाञ्च आत्यन्तिकः अनुत्पादः। ज्ञायते वा? पूर्वं शरीरेन्द्रियविषयाः उत्पन्नाः, तेषां विनाशः। यानि उत्पत्स्यन्ते तेषां सर्वथा उत्पत्त्यभावः। इदानीं कश्चन बन्धः पूर्वम् आसीत्, तस्य निवृत्तिः अपेक्षिता। आगामि बन्धः अस्ति किल, तस्य अभावः एव रक्षणीयः। कथम् अत्यन्त अनुत्पत्तिः, कथम् अत्यन्तम् अनुत्पादः भवितुमर्हति? अनुत्पादः इति शब्दः पारिभाषिकशब्दः, प्रागभावपरः। ये प्रागभावम् अतिरिक्ततया स्वीकुर्वन्ति प्राचीनाः, ते प्रागभावस्य अनुत्पादशब्देन व्यवहारं कुर्वन्ति। अनुत्पादो नाम प्रागभावः। प्रागभावं ये न स्वीकुर्वन्ति तेषां मते अनुत्पादः एव, उत्पत्त्यभावः एव। अनुत्पन्नानाञ्च आत्यन्तिकः प्रागभावः। प्रागभावस्य रक्षणं सर्वदा प्रागभावः वर्तते। कथम् अत्यन्त अनुत्पत्तिः, कथं बन्धः अस्य सर्वथा न भविष्यति चेत् उत्पादकयोः धर्माधर्मयोः निःशेषयोः परीक्षयात्। धर्माधर्मौ यदि भवतः तदानीं किल बन्धः भविष्यति। धर्माधर्मौ बन्ध हेतु। अधर्मः यथा बन्धस्य कारणं तथा धर्मोऽपि बन्धस्य कारणम्। अधर्मः यथा बन्धस्य कारणं तथा धर्मोऽपि बन्धस्य कारणं। तदेव उच्यते उत्पादकयोः धर्माधर्मयोः निःशेषयोः परीक्षयात्। निःशेष परीक्षयः भवति। सोऽयं प्रपञ्च सम्बन्धः बन्धः तद्विमोक्षश्च मोक्षः। तद्विमोक्षश्च मोक्षः। अवगतं वा? इति प्रथमतः उक्तमस्ति। इतः परं सिद्धान्तः उच्यते नन्वेवम् अशेष धर्मक्षयान् मुक्तस्य न किञ्चित् सुखं स्यात् ततश्च पुरुषार्थो मोक्षः इति। तत्र अशेष धर्मक्षयः भवति, तेन किं भवति? सुखं न भवति। सुखं प्रति धर्मः कारणं, सुखं प्रति धर्मः कारणम्। अशेष धर्मक्षयः भवति चेत् सुखं न भविष्यति। आगामि धर्मोत्पत्तिस्तु नास्ति, तर्हि सुखमेव नास्ति चेत् अयं पुरुषार्थः भवति वा? ततश्च अपुरुषार्थो मोक्षः स्यात् इति चेत् नैष दोषः। न हि धर्मजन्यः मुक्तस्य आनन्दः, तथा मुक्तस्य आनन्दः धर्मजन्यः न भवति। तथा सति उत्पत्तिमत्वात् विनाशी स्यात्। तत्र अपनरावृत्तिश्रुतेः विरोधः स्यात्। पश्यन्तु, तत्र धर्मजन्यत्वे मोक्षस्य धर्मजन्यत्वे मोक्षो नाम आनन्दः इति चेत् अयम् आनन्दः यदि धर्मजन्यः तर्हि जन्यत्वात् अनित्यत्वं भवति। परन्तु अयं न प्रश्नः खलु। प्रश्नस्तु धर्मक्षया मुक्तस्य न किञ्चित् सुखं स्यात् इति, अपुरुषार्थमोक्षः। तदेव प्रश्नः कः? प्रश्नस्तु मोक्षे आनन्दो नास्ति इति अभिप्रायेण। मोक्षे आनन्दः न भवति, तर्हि मोक्ष अपुरुषार्थः भवति किल? एवं प्रश्नः यथा जनः पुरुषार्थमेव इच्छति, अपुरुषार्थं मोक्षं को वा इच्छति इति प्रष्टुः आशयः। समाधानं वदति नैष दोषः। मोक्षः धर्मजन्यश्चेत् तत्र आनन्दः अपेक्षितः इति भवता उच्यते। मुक्तस्य आनन्दः धर्मजन्यः इति वक्तुं न शक्यते। मुक्तस्य आनन्दः नास्ति चेत् अपुरुषार्थत्वं भवति। अयम् आनन्दः धर्मजन्यः न भवति। तथा सति उत्पत्तिमत्वात् विनाशी स्यात्। यद् उत्पद्यते भावरूपं वस्तु तत् विनाशी भवति। एवं किल? भावत्वे सति उत्पत्तिमत्वं यत्र यत्र भवति तत्र तत्र विनाशित्वं भवति इति निर्णयः। तर्हि किं भवति? विनाशित्वे सति अपुनरावृत्तिश्रुतेः विरोधः। न च पुनरावर्तते इति श्रुतिः वर्तते किल? न च पुनरावर्तते इत्यस्य मोक्षस्य नित्यत्वं वदति श्रुति। विरोधः स्यात्। अतः एवं वदति अयम् आत्मानन्दः स्वाभाविकः। पूर्वं तु किम् उक्तं? प्रपञ्च सम्बन्ध विलयः मोक्षः आत्यन्तिकः विलयः मोक्षः इत्युक्तम्। इदानीं वदति स्वाभाविकः आत्मानन्दः
तत्र आविर्भवति संसारेण अभिभूतः निर्मुक्त संसारस्य अभिव्यक्तौ भोग्यो भवति निर्मुक्त संसारस्य पुरुषस्य अभिव्यक्तौ सत्यां भोग्यो भवति स्वाभाविकत्वे च आनन्दस्य आनन्दं ब्रह्मेति श्रुतिसहस्रं प्रमाणं तत्र आत्मनः आनन्दः स्वाभाविकः मया आरम्भात् प्रभृति उच्यते अयं च ग्रन्थकर्ता आत्मातिरिक्तं ब्रह्म जीवात्मातिरिक्तं ब्रह्म इति विषये उदासीनः एव वर्तते ब्रह्मशब्दमपि ब्रह्मशब्दम् आत्मनि प्रयुङ्क्ते आत्मशब्दमपि आत्मनि प्रयुङ्क्ते यतः ब्रह्मविषये किमपि न वदति ब्रह्मविषये किमपि न वदति आनन्दं ब्रह्म इति वचनं तावत् जीवात्मपरम् इति व्याख्यायते मुक्तौ आनन्दम् अङ्गीक्रियते अंगीक्रियते स्वाभाविक मुक्तौ आनन्दः नाम स्वरूपानन्दः स्वरूपानन्दः अङ्गीक्रियते कश्चन आनन्दः न जायते सत्यम् आत्मा तावत् आत्मनि स्वाभाविकः कश्चन आनन्दः वर्तते स्वरूपे कश्चन आनन्दः वर्तते आनन्दस्वरूपः आत्मा इति न नैयायिकात् भिन्नः अयम् आत्मनि स्वाभाविकः कश्चन आनन्दः वर्तते सः आनन्दः संसारदशायाम् अनभिव्यक्तः निर्मुक्त संसारस्य अयम् अभिव्यक्तः भवति भोग्यो भवति तत्र किं प्रमाणम् आनन्दं ब्रह्म इति वाक्यं प्रमाणं ननु सुखाभावेपि श्रुतिरस्ति अशरीरं वावसन्तं न प्रिया प्रिये स्पृशतः इति सुखं नास्ति तार्किकः पृच्छति सुखं नास्ति इत्यत्रापि श्रुतिरस्ति किल न ह वै सशरीरस्य सतः प्रिया प्रिययोः अपहतिरस्ति अशरीरं वावसन्तं न प्रिया प्रिये स्पृशतः इति तत्र वदति सत्यं विषयसुखाभिप्रायं तु एवं जातीयकम् अन्यथा आनन्दश्रुति विरोधात् इदं तु विषयसुखाभिप्रायकं न ह वै सशरीरस्य प्रिया प्रिययोः प्रियं नाम सुखम् अप्रियं नाम दुःखं विषयसुखं विषयदुःखं विषयसुखं नाम विषयेण जायमानं सुखं विषयेण जायमानं दुःखम् इदं सर्वमपि धर्माधर्मनिमित्तकं सुखं दुःखं च सशरीरस्य भवति अशरीरस्य तु न भवति मुक्तस्य न भवति इति अर्थः तत्र अन्यथा आनन्दश्रुतिविरोधात् आनन्दश्रुतेः विरोधः अथ सुखाभाववचनबलेन आनन्दवचनमेव दुःखाभावाभिप्रायं किमिति न व्याख्यायते तत्र वदति सुखाभाववचनबलेन सुखं नास्ति इति वचनमस्ति सुखं नास्ति इति वचनमस्ति दुःखाभावः स्वीक्रियतां तर्हि इति चेत् तत्र सुखं नास्ति इति वचनमस्ति तद्वचनबलेन आनन्दशब्दस्य दुःखाभावः इति अर्थवर्णनं कुतः न क्रियते इति तार्किकस्य प्रश्नः भाष्यकारेण उक्तं न्यायभाष्ये किमिति तत्र आत्यन्तिक सुखवचनेपि न विरोधः इति भाष्यमस्ति भाष्ये तदत्यन्त विमोक्षः अपवर्गः इत्यत्र भाष्यम् एवं वर्तते तत्र दुःखाभावाय घटमानः सुखमपि जहाति मधुविष संपृक्त अन्नभोजने विषं कश्चन जहाति तदर्थं मध्वपि जहाति तत्र विषमस्ति तत् हातुम् इच्छति तत्र मधु अस्ति किल इति चेत् तदपि त्यक्तव्यम् एतादृशवाक्यं तत्र वर्तते अनन्तरं इदमपि भाष्ये उक्तमस्ति आनन्दवचनम् अस्ति किल श्रुतौ इति चेत् आनन्दवचनम् आत्यन्तिक दुःखाभावपरमेव इति अन्तिमवाक्यं वर्तते तत्र सूत्रव्याख्याने तदेव वदति सुखाभाववचनानाम् अत्यल्पत्वात् तेषामेव अन्यथाकरणं युक्तं न भूयसाम् आनन्दवचनानाम् आनन्दवचनानि भूयांसि सन्ति सुखाभाववचनानि अन्यथा व्याख्यायन्ते वैषयिक सुखाभावपरतया व्याख्यायन्ते भूयसां स्यात् सधर्मत्वम् इति न्यायः 12 अध्याये भूयसां स्यात् सधर्मत्वम् इति न्यायः उक्तः वर्तते तत्र वर्णकद्वयम् अस्ति
वर्णकद्वयं वर्तते। इन्द्रागच्छ हरिवा आगच्छ मेधातिथे इति तत्र वर्तते निगदः। तस्य तावत् सुब्रह्मण्य आह्वानमिति नाम। तत्र आग्नेयी विकृतौ तत्र विचारः क्रियते। अस्तु, भूयसां स्यात् सधर्मत्वम् इति न्यायः। किञ्च आनन्दशब्दस्य दुःखाभावपरत्वे अत्यन्त स्वार्थहानिः भवति। सुखशब्दस्य तु सामान्यवचनस्य विशेषेऽपि व्याख्याने नातीव स्वार्थहानिरिति तदेव युक्तं। पश्यन्तु, आनन्दशब्दस्य दुःखाभावः अर्थः इति उच्यते चेत् अत्यन्त स्वार्थहानिः भवति, अत्यन्त स्वार्थहानिः भवति। सुखशब्दस्य सामान्यवचनस्य वैषयिक सुख स्वाभाविक सुख उभयपरस्य सुखशब्दस्य स्वाभाविक तत्र किम् अस्ति, सुखं नास्ति इति वर्तते, सुखं नास्ति इति वर्तते, प्रियं नास्ति इति वर्तते। तत्र अस्माभिः किं व्याख्यायते, वैषयिक सुखं नास्ति इति व्याख्यानं क्रियते। सामान्य शब्दस्य प्रिय शब्दस्य वैषयिक प्रिय परत्वेन व्याख्यानं क्रियते, वैषयिक प्रिय परत्वेन व्याख्यानं क्रियते। अवगतं वा? वैषयिक प्रिय परत्वेन व्याख्यानं क्रियते। सामान्य वचनस्य विशेषे पर्यवसानम् इष्टं, तदानीं स्वार्थहानिः नातीव भवति। पश्यतु, घटः अस्ति, द्रव्यम् इति उच्यते। द्रव्यशब्देन घटः द्रव्यविशेषः वक्तुं शक्यते। लोके जनः पृच्छते, भवता सविधे कियत् द्रव्यमस्ति इति। तेन केन अभिप्रायेण पृष्टं, धनं कियदस्ति इति पृष्टं। सामान्यवाचकशब्दस्य द्रव्यशब्दस्य द्रव्यविशेषपरत्वं तु इष्यते। ब्रह्मसूत्रेषु वर्तते अधिष्यत्वादिगुणकः धर्मोक्तेः इत्युच्यते। धर्मोक्तेः नाम यस्य कस्यचित् धर्मस्य उक्तेः इत्यर्थो वा? तत्र परमात्मा असाधारण धर्मोक्तेः इत्यर्थः। एवं शब्दादेव प्रमितः इत्यस्ति। शब्दशब्देन शब्दविशेषः विवक्षितः, परिणामात् इत्यस्य परिणामविशेषः विवक्षितः। तद्वत् अत्रापि सुखशब्दस्य तु सामान्यवचनस्य विशेषेऽपि व्याख्याने नातीव स्वार्थहानिः इति तदेव युक्तं। प्रियशब्दस्य सुखवाचकस्य सुखविशेषपरत्वम् उच्यते। सुखविशेषो नास्ति, वैषयिक सुखविशेषो नास्ति इति उच्यते। आनन्दशब्दस्य दुःखाभावपरत्वे स्वार्थहानिः भवति। ननु विद्यमानोऽपि आनन्दः अननुभूयमानः किञ्चित्कर एव पृच्छति। इदानीम् अपि आनन्दः विद्यते, न अनुभूयते। स्वाभाविकः आनन्दः संसारदशायां वर्तते, परन्तु नानुभूयते इति भवता उच्यते। तेन किं प्रयोजनं? मम सविधे लक्षरूप्यकाणि सन्ति, मया नानुभूयन्ते चेत् तेन किं प्रयोजनम् इति चेत् विद्यमानोऽपि आनन्दः अननुभूयमानः अकिञ्चित्कर एव। न च मुक्तस्य सर्वकरणहीनस्य आनन्दानुभवः सम्भवति। मुक्तस्य करणहीनस्य इन्द्रियहीनस्य कथम् आनन्दानुभवः सम्भवति? स्वप्रकाशोऽयम् आनन्दः इति चेत् संसारावस्थायाम् अप्रकाशात् अयम् आनन्दः स्वप्रकाशश्चेत् संसारावस्थायां कुतः न प्रकाशते? ननु तत्रापि आनन्दस्वभावः पुरुषः प्रकाशत एव आत्मनि प्रेमोत्पत्तेः। न हि असुखे प्रेमोत्पत्ति संभवति, नापि अविज्ञाते सुखे। अत्र वदति तत्रापि संसारावस्थायामपि पुरुषः आनन्दस्वभावः पुरुषः प्रकाशते। कुतः? आत्मनि प्रेमोत्पत्तेः। आत्मनि प्रेम तावत् उत्पद्यते एव सर्वेषाम्। अहम् इति जनः मन्यते किल, तदानीं तावत् प्रेम्णैव पश्यति। अत्यन्तं शरीरे व्याधिग्रस्तः वर्तते, चलितुं न शक्नोति, अन्धः जातः, कर्णौ कार्यं न कुरुतः। तदानीमपि सा किं वदति? अहं किमर्थं तिष्ठामि, मया गन्तव्यम् इत्यादिकं बहु वदति। अस्तु गच्छतु इत्युक्ते गच्छति वा?
अहं किमर्थं तिष्ठामि इति अहम् इति कथनकाले तस्य बहु तत्र स्वयं प्रेमास्पदं भवति। प्रेमास्पदम् अहं किमर्थं तिष्ठामि इत्येव पृच्छति। अहं किमर्थं तिष्ठामि, अत्यन्तं तत्र सुखार्हः अहं दुःखम् अनुभवामि इति किल अर्थः। तत्र अहम् इति शब्देन स्वस्य प्रियत्वं सर्वथा अभिव्यज्यते। तदेव अत्र वदति, आत्म प्रकाशत एव आत्मनि प्रेमोत्पत्तेः न हि असुखे प्रेमोत्पत्तिः सम्भवति। तत्र असुखे असुखे इत्यस्य कः विग्रहः, न विद्यते सुखं यस्य न विद्यते सुखम इति अर्थः वा अथवा सुखभिन्ने। अत्र सुखभिन्ने प्रेमोत्पत्तिः न भवति। सुखम अविज्ञातं चेत् प्रेमोत्पत्तिः न भवति। सुखम विज्ञातं चेदेव प्रेम भवति। सुखज्ञानम् अस्ति चेदेव प्रेम जायते इति। किमिदानीम् अस्माभिः आत्मा सुखरूपः अनुभूयते। तत्र एवं प्रश्नः कृतः। कः प्रश्नः कृतः? संसारावस्थायामपि ननु इति प्रधान प्रश्नः अनुवर्तते। मध्ये ननु इति सिद्धान्तिनः समाधानम्। आनन्दस्वभावः पुरुषः संसारावस्थायामपि प्रकाशते इति वक्तुं शक्यते इति मध्ये प्रश्नः। तत् समाधानं वदति पूर्वपक्षी। किमिदानीम् अस्माभिः आत्मा सुखरूपः अनुभूयते। सत्यमिति ब्रुवाणस्य अतिसाहसिकस्य नूतनं वाच्यम्। आत्मा सुखरूपः अस्माभिः अनुभूयते वा न? यदि कश्चन आत्मा सुखरूपः अनुभूयते इति वदति कश्चन, तस्य उत्तरं किमपि न वक्तव्यम्। आत्मा सुखरूपः न भवति। यदि संसारिणः परमानन्दम् अनुभवेयुः ततः मुक्तस्य न कश्चित् अतिशयः। संसारिणः पुरुषः स्वात्मसुखम् अनुभवन्ति इति भवान् यदि वदति, किं भवता उक्तम्? अविज्ञाते सुखे प्रेमोत्पत्तिः न भवति। असुखे सुखभिन्ने प्रेमोत्पत्तिः न भवति। सुखज्ञानाभावे प्रेमोत्पत्तिः न भवति। प्रेम नाम इच्छा विशेषः। प्रेमोत्पत्तिं प्रति सुखम् अपेक्षितं, सुखज्ञानञ्च अपेक्षितम् इति सिद्धान्तिना उक्तं। तेन किं भवति? इदानीं तावत् आत्मानुभवः तस्य वर्तते, एवञ्च आनन्दानुभवः इदानीमपि वर्तते इत्युक्तौ सः पृच्छति, तथा नास्ति किल? यदि अयमेव आनन्दानुभवः संसारदशायामपि वर्तते तर्हि मुक्तस्य अस्य च कः भेदः? अयं यदि सुखस्वरूपः आत्मा तदेव अपुरुषार्थत्वं मोक्षस्य आपद्येत। इदानीमेव परमानन्दमयम् अनुभवेत् तर्हि इदानीं सः नेच्छति किल? इदानीन्तनस्थितिं सः नेच्छति किल? तर्हि इदानीन्तनस्थितिरेव अनन्तरं भविष्यति इत्युक्तौ कोऽपि मोक्षं नेच्छेत्। अतः बलात् असुखरूपस्यापि आत्मनः प्रेमविषयत्वं दृष्टत्वाद् अङ्गीकर्तव्यम्। आत्मा सुखरूपः नास्ति, परन्तु प्रेमविषयः भवति। सुखस्वरूपः आत्मा नास्ति, तथापि सर्वेषां प्रीतिविषयः भवति आत्मा। दृष्टत्वाद् अङ्गीकर्तव्यं। लोके तथैव पश्यामः किल? सर्वस्यापि स्वस्व आत्मा प्रियः एव भवति, परन्तु आत्मा सुखस्वरूपः न। एतत् सर्वं किमर्थम् उक्तम्? एतत् सर्वं तत्र स्वप्रकाशोऽयम् आनन्दः, स्वप्रकाशः अयम् आनन्दः इति पक्षः इदानीं खण्डितः। स्वप्रकाशः अयम् आनन्दः इति पक्षः इदानीं खण्डितः। केन खण्डितः? पूर्वपक्षिणा खण्डितः। पूर्वपक्षिणा स्वप्रकाशः अयम् आनन्दः इति पक्षः खण्डितः। इतः परम् अथ स्वप्रकाशोऽपि आनन्दः संसारावस्थायाम् अभिभूतः न प्रकाशते। अयम् आनन्दः स्वप्रकाशः एव। भवता स्वप्रकाशोऽयम् आनन्दः इति पक्षः खण्डितः। संसारावस्थायाम् अप्रकाशात्
इदानीं स्वप्रकाश आनन्दः संसारावस्थायाम् अभिभूतः इति चेत् अभिभवो नाम कः? प्रकाशनिवारणं न च प्रकाशमानस्य अप्रकाशनं सम्भवति। प्रकाशमानस्य अप्रकाशनं कथं भवति? यदि तु नैव प्रकाशते संसारावस्थायां तस्याम् अवस्थायाम् असतः प्रकाशस्य मुक्तावस्थायाम् उत्पद्यमानस्य कारणं वक्तव्यं। तत्र संसारावस्थायाम् आनन्दः वर्तते, सः आनन्दः न प्रकाशते, अभिभूतत्वात् न प्रकाशते। अभिभवो नाम किं भवति? सजातीयग्रहणकृतम् अग्रहणम् इति उच्यते। सजातीयग्रहणकृतम् अग्रहणम् इति नैयायिकैः भाष्ये न्यायभाष्ये उक्तमस्ति। बलवत् सजातीयसम्बन्धः इति दिनकरीये उक्तमस्ति। तत् भवतु। एतैः उच्यते प्रकाशनिवारणम् अभिभवः। अत्र प्रश्नः प्रकाशमानस्य आनन्दस्य अप्रकाशनं कथं सम्भवति? प्रकाशैकस्वभावस्य स्वप्रकाशः इति भवता उच्यते। स्वप्रकाशस्य आनन्दस्य प्रकाशैकस्वभावस्य आनन्दस्य अप्रकाशः कथं वक्तुं शक्यते? अवगतं वा? संसारावस्थायां तस्याम् अवस्थायाम् असतः प्रकाशस्य मुक्तावस्थायाम् उत्पत्तिः इत्युक्तौ कथम्? इदानीं न प्रकाशते आनन्दः, मुक्तावस्थायां प्रकाशते, प्रकाशस्य उत्पत्तिः भवति। कारणं किं? तत्त्वज्ञानमेव कारणम् इति चेत् विज्ञानमेव च प्रकाशाख्यस्य फलस्य कारणं। तच्च इन्द्रियाधीनं न च मुक्तस्य इन्द्रियाणि सम्भवन्ति इति कथम् आनन्दानुभवः स्यात्? मुक्तस्य इन्द्रियाणि न भवन्ति किल? तत्र तु मुक्तस्य इन्द्रियाणि न भवन्ति इत्यत्र विचारः कोऽपि नास्ति। तथा च इदानीं प्रश्नः पूरितः। किं प्रश्नः आरब्धः? कथं प्रश्नः आरब्धः? न च मुक्तस्य सर्वकरणहीनस्य आनन्दानुभवः सम्भवति इति प्रश्नः आरब्धः। समापितः मुक्तस्य इन्द्रियाणि न सन्ति, कथम् आनन्दानुभवः सम्भवति इति तत्र उच्यते। बाह्येन्द्रियाण्येव मुक्तस्य निवर्तन्ते, मनस्तु तस्याम् अवस्थायाम् अनुवर्तते। बाह्येन्द्रियाणि निवर्तन्ते, मनः अनुवर्तते। अतः आनन्दश्रुतिबलात् तस्य मोक्षावस्थायाम् आनन्दः प्रकाशते। मनोबलात् एवं ज्ञानं च न हि विज्ञातुर्विज्ञातेः विपरिलोपो विद्यते इति श्रुतेः। तत्र न हि विज्ञातुः आत्मनः विज्ञातेः आत्मनः विपरिलोपो न विद्यते। नाम ज्ञानं तु मुक्त्यवस्थायामपि वर्तते, मनोधीनं। विज्ञानघन एव इति उच्यते। घनश्रुतिः, विज्ञानघनश्रुतिः, विज्ञानघन एव। विज्ञानघनत्वं नाम सर्वथा विज्ञानं विहाय न भवति इत्यर्थः। तत्र सैन्धवघन दृष्टान्तः वर्तते किल? कदाचित् सैन्धवे रसघनः इत्युच्यते। तत्र सैन्धवे कदाचित् रसः भवति, कदाचित् न इति नास्ति किल? तत्र तु अनन्तरः अबाह्यः कृत्स्नः रसघन एव इत्युक्तम्। अन्तः बहिश्च इति। अन्तर्बहिश्च नाम तत्र आत्मनः अन्तर्भागः बहिर्भागः इति भागद्वयं वर्तते वा इति प्रश्नः भवति। तथा किमपि नास्ति। तत्र अत एव अनन्तरः अबाह्यः इति व्यतिरेकमुखेन उक्तमस्ति। तत्र रसः व्याप्तः वर्तते इत्यर्थः। प्रकृते आत्मन्यपि विज्ञानं व्याप्य वर्तते, परिपूर्णतया वर्तते इत्यर्थः। तस्मात् मुक्त्यवस्थायां मानसप्रत्यक्षेण परमानन्दम् अनुभवन् तत्र आगतवान्। मानसप्रत्यक्षेण परमानन्दम् अनुभवन् आत्मा अवतिष्ठते। स्वसिद्धान्तायम् आत्मा तावत् मानसप्रत्यक्षविषयः इति भाट्टसिद्धान्तः। मुक्त्यवस्थायाम् अयम् आनन्दविशिष्टतया आत्मानम् अनुभवति। आनन्दः अयं तावत् वैषयिकज्ञानं नास्ति। वैषयिकज्ञानं चेत् ज्ञाततालिङ्गक अनुमानवेद्यं
ज्ञातता लिंगक अनुमान वेद्यं वैषयिक ज्ञानं परन्तु तत्र तस्य मानस प्रत्यक्षं परमानंद परमानंद अनुभव रूपं वर्तते। इदानीं प्रश्नः भवति ज्ञानम् अनुमेयमेव इति उच्यते किल भवद्भिः ज्ञानम् अनुमेयमेव इति उच्यते किल सः सिद्धान्तः स्वीक्रियते सः सिद्धान्तः स्वीक्रियते अवगम्यते वा ज्ञानम् अनुमेयमेव इति सिद्धान्तस्तु एतैः अंगीक्रियते एव परन्तु मुक्तिदशायाम् आनंद विषयक अनुभवः भवति किल आनंद विषयक अनुभवः भवति किल सः अनुभवः मानस प्रत्यक्ष रूपः विषय प्रत्यक्ष विषय ज्ञानं सर्वमपि अनुमेयं तत्र मुक्तिदशायां विषया एव न भवन्ति किल बाह्य विषयाः के सन्ति तत्सम्बन्धस्तु अनेन त्यक्तः किल यत्तु तस्मात् कर्मक्षयादेव हेत्वभावेन मुच्यते न ह्यभावात्मकं मुक्त्वा मोक्ष नित्यत्व कारणमिति वार्तिकं तत्परमतम् इत्येव आनंद मोक्षवादिनो मतम् तत्र पूर्वं किम् उक्तमस्ति आत्यन्तिकः प्रपञ्च सम्बन्ध विलयः मोक्षः इत्युक्तम् इदानीम् आनंद मोक्षवादः उच्यते परन्तु तस्मात् कर्मक्षयादेव हेत्वभावेन मुच्यते कर्मक्षयः जातः कर्मक्षयो नाम धर्मक्षयः जातः पूर्वपङ्क्ति अस्ति तदुक्तं निजं यत्तु आत्मचैतन्यं तदुक्तं निजं यत्तु आत्मचैतन्यम् आनन्दश्च इष्यते च यः यच्च नित्यविभुत्वादि तैरात्मा नैव मुच्यते पश्यतु निजं यत्तु आत्मचैतन्यम् आत्मनः यत् निजं चैतन्यं वर्तते निजं चैतन्यं नाम ज्ञानम् आत्मनिष्ठं ज्ञानम् आनन्दश्च इष्यते आनन्दोऽपि वर्तते यच्च नित्यविभुत्वादि नित्यत्वं विभुत्वम् इत्यादिकं तैः आत्मा नैव मुच्यते नाम आत्मा तु अस्ति तस्य चैतन्यम् अस्ति ज्ञानम् अस्ति आनन्दः अस्ति नित्यत्वम् अस्ति विभुत्वम् अस्ति एतत् सर्वं मुक्तिकाले न गच्छति एतत् सर्वं तु स्वीक्रियते एव तत् निजम् आत्मचैतन्यम् इति उच्यते किल निजं स्वाभाविकम् आत्मचैतन्यम् इत्यर्थः तर्हि इदानीमपि आत्मविषयक ज्ञानम् अस्ति वा आत्मविषयक ज्ञानम् इदानीमपि अस्ति अनन्तरं आत्मचैतन्यम् इदानीमपि अस्ति वा इति चेत् निजम् इत्यस्य स्वाभाविकम् इति नार्थः निजम् इत्यस्य असाधारणम् इत्यर्थः स्वासाधारणम् यतः मनसा मुक्त्यवस्थायाम् आत्मचैतन्यं जायते आत्मविषयकं ज्ञानं जायते इति एवं अस्माभिः चिन्तनीयम् आत्मा अस्ति तद्विषयकं ज्ञानं जायते आनंद विषयकं ज्ञानं जायते आत्मनः नित्यत्वं विभुत्वं च स्वीक्रियते मुक्त्यवस्थायां परन्तु वार्तिकं कर्मक्षयादेव कर्मक्षयः जातः इति कृत्वा हेत्वभावेन मुच्यते हेतुर्नास्ति कर्म वर्तते चेत् किल संसारः भवति न हि अभावात्मकं मुक्त्वा प्रपंच संबंध विलयं मुक्त्वा त्यक्त्वा मोक्ष नित्यत्व कारणं न हि मोक्ष नित्यत्व कारणं किमपि नास्ति अभावात्मकं मुक्त्वा अभावात्मकं नाम प्रपंच विलयः इति न कर्मक्षयः कर्माभावं विना मोक्ष नित्यत्व कारणं किमपि नास्ति कर्माभाव मोक्षः नित्यः कुतः धर्माधर्म वियोगस्य नित्यत्वात् पुनः धर्माधर्मो न भवतः किल इति वाक्यमस्ति तद्वाक्यं आनंद परं वक्तुं कथं शक्यते धर्माधर्मो न भवतः अतः मुक्तिः इति किल उक्तमस्ति अत्र आनन्दः नोक्तः किल इति चेत् तद् इदं वार्तिकं तत् परमतम् इति परमत निराकरण प्रसंगे उक्तम् इदं परमत निराकरण प्रसंगेन उक्तत्वात् तत् परमतम् इति आनन्दमोक्षवादिनः वदन्ति परन्तु अत्र कथं विरोधः इति द्रष्टव्यं तस्मात् कर्मक्षयादेव
हेत्वभावेन मुच्यते हेत्वभावेन सुख दुःख हेतु अभावेन सः मुच्यते तर्हि कोऽर्थः मोक्षे सुखमपि नास्ति दुःखमपि नास्ति इति किल अर्थः भवति न हि अभावात्मकं मुक्त्वा मोक्ष नित्यत्व कारणं मोक्षः नित्यः कुतः अभाव रूपत्वात् सुख दुःखाभाव रूपत्वात् मया किम् उक्तम् अभावात्मकम् इत्यस्य कर्मक्षय कर्मक्षयः इत्यर्थः इति मया उक्तं तथा मास्तु इदानीं वदामि कर्मक्षयादेव हेत्वभावेन सुख दुःख हेत्वभावेन अयम् उच्यते न हि अभावात्मकं मुक्त्वा सुख दुःखाभावं मुक्त्वा यतः सुखाभावः दुःखाभावश्च मोक्षः अतः मोक्षः नित्यः अभावरूपत्वात् मोक्षः नित्यः अभावस्य नित्यत्वात् इत्युक्तं तद् परमत प्रसंगेन अवतारितत्वात् तत् परमतम् इति वदति अपरे तु आहुः अभावात्मकत्व वचनमेव स्वमतम् उपपत्त्यभिधानात् आनन्दवचनं तु उपन्यासमात्रत्वात् परमतम् केचन वदन्ति अभावात्मकत्व वचनमेव स्वमतम् उपपत्ति अभिधानात् हेत्वभावेन मुच्यते न हि अभावात्मकं मुक्त्वा मोक्ष नित्यत्व कारणम् इति उपपत्तिः उक्ता मोक्ष नित्यत्वं प्रति मोक्षः कुतः नित्यः अभावस्वरूपत्वात् इति हेतुः उक्तः तेन अभावात्मकत्व वचनमेव स्वमतं तत्र उपपत्तिः उक्ता आनन्दवचनं तु उपन्यासमात्रत्वात् परमतम् आनन्दः नास्ति इति अन्ये वदन्ति न हि मुक्तस्य आनन्दानुभवः सम्भवति कारणाभावात् मनः अस्ति किल इति चेत् न अमनस्कत्व श्रुतेः मुक्तिदशायां मनः नास्ति अमनस्कत्व श्रुतिः वर्तते अमनाः इति अस्ति किल अमनाः इति श्रुतिः अस्ति अप्राणो ह्यमनः वा अमनाः इति श्रुतिः वर्तते अमनस्कत्व श्रुतेः तत्र मनसा ज्ञानं जायते इति वक्तुं न शक्यते इति इतः परं मोक्षदशायां ज्ञानं नास्ति इति प्रतिपादयति श्वः पश्यामः वा।